ओम श्री गणेशाय नमः। श्री शिव महापुराणे द्वितीयायां रुद्रसंहितायां तृतीये पार्वती खंडे अर्थ चतुर्दशोऽध्याय। नारद उवाच। विष्णु शिष्य महाशैव सम्यगुक्तं तव्याविधे चरितं परमं होथिच् वायाक्ष शिवस्य च कस्तारकासुरो ब्रह्मान् येन देवा प्रपीडिता यस्य पुत्रस्य वै ब्रूहि तत्कथां च शिवाश्रयाम्। भस्मीचकार सकन्थं शङ्करक्ष स्मरं वशी तदपि ब्रूहि सुप्रीत्या दुत्यं तच्चरितं विभो कथं शिवा तपो तत्तयुग्रं चकार सुखेतवे कथं प्राप पतिं शम्भो मादिशक्ति जगत्परा एतत् सर्वमशेषेण विशेषेण महाबुधा ब्रूहि मे श्रद्धानाय स्वपुत्राय शिवात्मने। ब्रह्मवाच पुत्रवर्य महाप्राज्ञ सुरर्षेशंसितव्रत वच्मयहं शङ्करं स्मृत्वा सर्वं तच्चरितं शृणु। प्रथमं तारकस्यैव भवं शृणु नारदा यद्वदार्थमहायत्ना कृतो देवे शिवाक्षये। मम पुत्रो मरीचिर्य कश्यपस्तस्य चात्मजा त्रयोदशमिता स तस्य स्त्रियो दक्षसुताक्षया दितिज्येष्ठा च तत्स्त्रीः सुषुवे सा सुतद्वयं हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षो नुजस्तथा तो हतो विष्णुना दैत्यो नरसिंहो क्रोडरूपता सुदुःखदो ततो देवा सुखमापुक्ष निर्भया दितिक्ष दुःखिता सीत्सा कश्यपं शरणं गता पुनः संसेव्य तं भक्त्या गर्ममाधत् सुव्रता तदीज्ञाय महेन्द्रोऽपि लब्धच्छिद्रो महोदमी तदर्भं व्यच्छिन्नत्र प्रविश्य पविनामुः तद्व्रतस्य प्रभावेन न तद्भ्रोममार स्वपन्तया देवयोगेन सप्त सप्त भवन्सुता देवासु संसुतास्ते च नामतो मरुतोऽखिला स्वर्गं युस्तु देदेन्द्रेण देवराजातं सात्कृता पुनर्दिति पतिं भेजे अनुतप्ता निजकर्मता चकार सुप्रसन्नं तं मुनि परम सेवया कश्यपुवाच तपाकुरुच शुचिर्भूत्वा ब्राह्मणश्रायुतं समाचेदविष्यति तत्पूर्वं भविता ते सुतस्तदा तथादित्या कृतं पूर्णं ततपश्रद्धया मुने तथा पत्यो प्राप्य गर्भं सुषुवे तादृशं सुतं वजाङ्गं नाम सौभृद्रेदिति पुत्रो मरोपमा नाम तुल्य तनुर्वीरा सुप्रतापयुधा वाद्वली जननी शासनात् सद्य स सुतो निर्जरा दीपं बलाद्धृत्वा ददो दण्डं विविधं निर्जरानपि दिति सुखं तीवाप दृष्ट्वा शक्रादि दुदर्शाम अम्रापि शुक्राध्या जगमुर्दुःखं स्वकर्मता तदाहं कश्यपेनाशु तत्र गत्य सुसामगी देवानत्याजयन् समात्सदा देवहिते रता दिवान् मुक्त्वा स वज्रांस्तथा प्रोवाच सादरं शिवभक्तो अतिशुद्धात्मा निर्विकार प्रसन्नधि व्रजाङ्गुवाच इन्द्रो दुष्टप्रजाघाती मार्तुमे स्वार्थसाधका सफलं प्राप्तवानद्य स्वराज्यं हि करोतु स मातुराज्ञावशाद् ब्रह्मान् कृतमे तन्मयाखिलं न मे भोगाभिलाषो वे कस्यचिद्भुवनस्य हि
तत्त्वसारं विधे ब्रूहि महावेदविदाम्बरा येन स्यां सुसुखी नित्यं निर्विकारप्रसन्नधि तच्छ्रुत्वा मुनेवोचं सात्विको भाव उच्यते तत्त्वसार इति प्रीत्या सृज्यां येकाम्बरां स्त्रियं वराङ्गीनां तां दत्त्वा तस्मिदिति सुताय वै अयां स्वधां सुप्रीता कश्यपस्तति पतापि च ततो दैत्य स वज्रांग सात्विकं भावमाश्रिता आसुरं भावमुत्सृज्य निर्वैर सुखमाप्तवान् न बभूव वारंग्या हि हृदि भावोत् सात्विका सकामा स्वपतिं भेजे श्रद्धया विविधं सति अथ तत्सेवनादाशु सन्तुष्टो भून् महाप्रभु स वज्राङ्गपतिस्तस्या उवाच वचनं तदा वज्राङ्ग उवाच किमच्छसि प्रिये ब्रूहि किं ते मनसि वर्तते तच्छ्रुत्वा न मे तं प्राह सा पतिं स्वमनोरथं वराङ्गुवाच चेत्प्रसन्नो भवस्त्वं वै सुतं मे देहि सत्पते महाबलं त्रिलोकस्य जेतारं हरिदुःखदं ब्रह्मवाच इति श्रुत्वा प्रियावाक्यं विस्मितोऽभूत् आकुला उवाच हृदि सज्ञानी सात्विको वैर्वर्जिता प्रियेच्छति विरोधं वै सुरमेर् न हि रोचते किं कुर्या हि कं गच्छेम कथं नश्येन मेपना प्रिया मनोरथश्रवन् पूर्णं स्यातित्रज जगदेवता कलेशयुगनित्रम्भ्यो देवाक्ष मुन्यस्तथा न पूर्णं स्याति प्रिया कामस्तदा मे नरको भवेत् दिद्यापि धर्म हानिर्वे भवतीत यनुशुश्रुवान् वज्रांग इत्थं बभ्राम स मुने धर्मसङ्कटे बलाबलं द्योस्तत्र विचिचन्त च बुद्धिता शिवेच्छया स हि मुने वाक्यं मेने स्त्रियो बुधा तथा स्थितवती वचा प्राह प्रियां प्रति स दैत्यराट् तदर्थं करोत्रीवं तपोऽन्यदुष्करं स तु मासमुद्दिश्य सुप्रीत्या बहुवर्ष जितेन्द्रिय वरं दातुमगातस्मै दृष्ट्वाहं तत्पो महत् वरं ब्रूहि हावोचं तं सुप्रश्नेन चेतसा वज्राङ्गस्तु तदा प्रीतं मा दृष्ट्वा खे स्थितं विभुं सुप्रणम्य बहुस्तुत्वा वरं वव्रे प्रियाहितं वज्राङ्गुवाच सुतं देहि स्वमातुर्मे महाहितकरं प्रभु महाबलं सुप्राप्तं सुस्मर्थं तपोनिधिं ब्रह्मवाच इत्याकर्ण्य च तद्वाक्यं तथा स्तिवत्यब्रवं मुने अयां स्वधाम तद्धत्वा विमना संस्मरन् शिवम् इति श्रीशिवमहापुराणे द्वितीयायां रुद्रसंहितायां तृतीये पार्वतीखण्डे तारकोत्पतो वज्राङ्गोत्पत्ति पति तपोवर्णन नामो चतुर्दशोऽध्याय। अथ पंचदशोऽध्याय। ब्रह्मवाच अथा स गर्भमाधत्त वरांगी तत्पुरादरात् स ववार्ध भयन्तरे हि बहुवर्षेषु तेजसा तथा सा समय पूर्णे वरांगी सुषुवे सुतं महाकायं महावीर्यं प्रज्वलन्तं दिशो दशा तदेव च महोत्पाता बभूवर्दुर्दुःखेतवा जायमन्यमाने सुते तस्मिन् वारङ्गासुरदुःखदे दिवि भुव्यन्तरिक्षे च सर्वलोकभयङ्करा
अनर्थसूचकासात् तात त्रिविधास्तान् ब्रवीमयम् सोलाकाक्षशनैपेतुर् महाशब्दा भयङ्करा उद्यम चक्रुर्कृष्टा केतवो दुःखदायका चचाल वसुधा सादृज जज्वलु सकला दिशा चुक्षुभु सरिता सर्वा सागराक्ष विशेषता भूतकारा निरङ्घोरान् खरः मरूर्ध्व ध्रुवो अन्मूल्यं महावृक्षान् वातयानि कुरजो ध्वज सराहो सूर्यविधो वस्तु महुपरिद्यो भवन् महाभयस विप्रेन्द्र सूचका सुखारका महीधवी विरे भक्ष निर्घाता भयसूचका रत्निहार्दुल दत्तुल्लाक्ष जगिरे वसरे तथा श्रिगा लोलुकटाङ् रेवर्मन्तयो मुकुतो नलम् अन्तर्गामेषु विकटं प्रणेदुर्शिवा शिवा यतस्तत्तोग्रमासिंहा उन्मय शिरोधरां सङ्गीतव्रो तव्द्रोदन्न नवदव्यमुञ्चन् विविधान् रवान् खकारभसामता खुरेर्घन् नन्तोरसां खरा वरूथशस्तदातात पर्यधाव वनितस्तता खगा उत्पत्तनी दाद्रास्भास्त्रस्तमानसा क्रोशन्तो व्यग्रचित्ताक्ष स्थितिमार्पुन्कुत्रचित् शक्रुमूत्रं कार्षुक्षगोष्ठे रण्यभयाकुला बभ्रमो स्थिति मापूर्ण पश्ववास्तीर्यदा इव गवोत्रसन्न शीघ्रदोहा बाष्प नेत्राभयाकुला तो यदा अभवंस्तत्र भयदा पूवर्षिणा वयूर्दन्त्र प्रतिमास्तत्र देवनाममुत्पत्तिर्ष्णव विनानिलं द्रुमापेतुर्गृहयुधं बभूवके इत्ययादिका पाता जगिरे मुनिः सतम् अज्ञानिनो जनास्तत्र मेनिरे विश्वसम्पल्वम् अथ प्रजापतिर्नामा करोतस्यासुरस्य वे तारकेति विचार्येव कश्यपो हि महोजसा महावीर सहसा वज्यमानात्तं पौरुषा ववृधे तस्यं सारेण कायेनाद्रिपतिर्यथा अथोस तारको दैत्यो महाबलपराक्रमा तपाकर्तु जनन्याक्षाज्ञां ययाचे महामना प्राप्ताज्ञ स महामायी मायिनापि मोहका सर्वदेवयज्ञं कर्तु तपोर्थमन् आदधे मधोर्वन्नमु पाग्मय गुर्वाज्ञा प्रतिपालका विधिमुद्दिश्य विधिवत्तपस्ततेपे सुदारुणम् ऊर्ध्वबाहुक्षेपादो रविं पश्यन्स चक्षुषा शतवर्षं तपश्चक्रे दृढचितो दृढवृत्ता अङ्गुष्ठेन भुवं स्पृष्ट्वा शतवर्षं च तादृशा तेपे तपो दृढात्मा स तारको सुरराट प्रभु शतवर्षं जलं प्राशन्नच् शतवर्षं च वायुभुक् शतवर्षं जले तिष्ठत् शतं च स्तन्निडले तत्पता शतवर्षं तथा चाग्नो शतवर्षमधोमुखा शतवर्ष तु हस्तस्य तलेन च भुवं स्थितः शतवर्षं तु वृक्षस्य शाखामालम्ब्य वैमुने पादाभ्य शुचिधूमिः पिमुक्षाधो मुखस्तथा एवं कष्टरं तेपे सुत्तपा स तु दैत्यराट् काममुद्दिश्य विधिवच्छृण्वतामपि दुःसमा तत्रैव तपतस्तस्य महतेजो विनिसित्रत्मा शिरस्य सर्वंस सर्पी महोपद्रव कृन्मुने तेनैव देवलोकास्ते दग्धप्राया बभूविरे
अभीतो दुःखमापन्ना सर्वे देवर्षयो मुने इन्द्रक्ष भयमापेदे अधिकं देवेक्षरस्तदा तपस्यत्यद्य कक्षिदे मत्पदं दर्शयिष्यति अकाण्डे चैव ब्रह्माण्ड संहर्षत्यं प्रभु इति संशयमापन्ना निक्षम्नोपलेभिरे तथा सर्वेषु सम्मन्त्र्य मिथस्ते निर्जरर्षय मल्लोकं गमं भीतादीनामासमुपस्थिता मा प्रणम्य सुसंस्तूय सर्वे ते किलष्ट चेतसा कृतसंवाञ्जलयो म्राहावृतं सर्वं नहि वेदयन् अहं सर्वं सुनिश्चित्य कारणं तत्सद्धिया वरं दातुं गतस्तत्र यत्र तप्यति सोऽसुरा अवोचं वचनं तं वै वरं ब्रहूतयं मुने तपस्तप्तं तव यातीव्रं नादेयं विदिते तव इत्येवं मधुचातुश्रुत्वा तारका स महासुरा मा प्रणम्य सुसंस्तूय वरं व्रेति दारुणं तारकुवाच त्वयि प्रसन्ने वरदे किं साध्यं भवेन्न मम अतो याचे वरं त्वत्ता शृणु तन्मे पितामह यदि प्रसन्नो देवेश यदि देयो वरो मम देयं वरद्वयं महाकृपां कृत्वा ममोपरि त्वया च निर्मिते लोके सकलेऽस्मिन् महाप्रभु मतुल्यो बलवानूनं न भवेतोऽपि वै पुमान् शिववीर्यसमुत्पन्ना पुत्रा सेनापतिर्यदा भूत्वा शस्त्रं क्षिपेन्महा तदा मे मरणं भवेत् इत्युक्तोऽथ तदा तेन दैत्येनाहमनीश्वरा वरं च तादृशं दत्त्वा स्वलोक गमं द्रुतं दैत्योऽपि स वरं लब्ध्वा मनसेऽपि सत्मुत्तमं सुप्रसन्नतरो भूत्वा शोणिताख्यापुरं गता अभिषक्तस्तदा राज्ये त्रैलोक्यस्यासुरे सह शुक्रेण दैत्यगुरुना अज्ञासे मे स महासुरा ततस्तु स महादैत्यो भवत्त्रैलोक्य नायका स्वाज्ञां पर्वत्यामास पीडयन् सचराचरम् राज्यं चकार विधिवत् त्रिलोकस्य स तारका प्रजाक्षपालयामास पीड्य निर्जराधिकान् तथा स तारको दैत्यस्तेषां रत्नान्युपाददे इन्द्रादिलोकपालानां स्वतो दत्तानि तद्दयात् इन्द्रनैरावतस्तस्य भयात् तस्मै समर्पिता कुबेरेण तदा दत्ता निध्यो नवसंख्यका वरुणेन हया शुभ्रा ऋषिभिः कामकृत् तथा इन्द्रेणोचे श्रवा दिव्यो भयात् तस्मै समर्पिता यत्र यत्र शुभं वस्तु दृष्टं तेनासुरेण हि ततद्दत् गृहीतं तरसा निसारस्त्रिभवोऽभवत् समुद्राक्ष तथा रत्नान्यदुस्तस्मै भयान्मुने अकृष्पच्चयासीत पृथ्वी प्रजा काम दुघाखिला सूर्यक्ष तपते तद्वत्तद् दुःखं न यथा भवेत् चन्द्रस्तु प्रभया दृश्यो वायु सर्वानुकूल्यवान् देवानां चैव यद्द्रव्यं पितृना च परस्य च तत्सर्वं समुपादत्त सुरेण दुरात्मना वशीकृत्य स लोकांस्त्रीन् अन्नसव्यमिन्द्रो बभूव य अदित्य प्रभुक्षासि द्राज्यं चक्रिदुत्तं वशी निसार्य सकलान् देवान् दैत्यान् स्थापय तथा स्वयं नियोजयामास देवयोनि स्वकर्मणि अथ तद्वाधिता देवा सर्वे शक्रपुरोगमा मुने मा शरणं जग्मुर्
नाथा अतिविह्वला इति श्रीशिवमहापुराणे द्वितीयायां रुद्रसहितायां तृतीये पार्वतीखण्डे तारकासुर तपोराज्यवर्णनं नाम पञ्चदशोऽध्यायः।